चतुर्थोऽध्यायः अथातो रक्तपित्तचिकित्सितं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। विहरन्तं चितात्मानं पञ्चगङ्गे पुनर्वसुं प्रणम्योवाच निर्मोहम् अग्निवेशो अग्निवर्चसं भगवन् रक्तपित्तस्य हेतुरुक्ता सलक्षणाः वक्तव्यं यत्परं तस्य वक्तुम् अर्हसि तद्गुरो। गुरुरुवाच महागदं महावेगम् अग्निवच्छीघ्रकारि च हेतुलक्षणाविच्छीघ्रं रक्तपित्तम् उपाचरेत् तस्य उष्णं तीक्ष्णम् अम्लं च कटूनि लवणानि च घर्मश्च अन्नविदाहश्च हेतुपूर्वं निदर्शितः। तैः हेतुभिः समुत्कृष्टं पित्तं रक्तं प्रपद्यते तद्योनित्वात् प्रपन्नं च वर्धते तत्प्रदूषयत् तस्य ऊष्मणो द्रवोर्धातुर्धातोर्धातो प्रसिच्यते स्विद्यत्यस्तेन संवृद्धिं भूयस्तद् अधिगच्छति संयोगाद् उष्णात् तत्तु सामान्यात् गन्धवर्णयोः रक्तस्य पित्तमाख्यातं रक्तपित्तं मनीषिभिः प्लीहानं च यकृच्छैव तधिष्ठाय वर्तते स्रोतांसि रक्तवाहिनी तन्मूलानि हि देहिनाम् सान्द्रं सपाण्डुसस्नेहं पिच्छिलं च कफान्वितं शाव अरुणं सफेनं च तनुवृक्षं च वातिकं रक्तपित्तं कषायाभं कृष्णं गोमूत्रसन्निभं मेचकागारधूमाभम् अञ्जनाभं च पैत्तिकं संसृष्टलिङ्गं संसर्गात् त्रिलिङ्गं सान्निपातिकम् एकदोषानुगं साध्यं द्विदोषं याप्यमुच्यते यत्त्रिदोषम् असाध्यं तत् मन्दाग्नेरतिवेगवत् व्याधिभिक्षीणदेहस्य वृद्धस्य अन्यश्च तश्रयत् गतिर्ऊर्ध्वम् अधश्चैव रक्तपित्तस्य दर्शिता ऊर्ध्वा सप्तविद्वारा द्विद्वारा त्वदधरा गतिः सप्तछिद्राणि शिरसि द्वे च अधः स अर्ध्यमूर्ध्वगं याप्यं त्वदोगं मार्गौ तु द्वाौ असाध्यं प्रपद्यते यदा तु सर्वछिद्रेभ्यो रोमकूपेभ्य एव च वर्तते तामसंख्येयां गतिं तस्याहुरान्तिकीं यच्च उभयाभ्यां मार्गाभ्याम् अतिमात्रं प्रवर्तते तुल्यं कुणपगन्धेन रक्तं कृष्णमतीव च संसृष्टं कफवाताभ्यां कण्ठे सज्जति चापि यच्चाप्युपद्रवैः सर्वैर्यथोक्तैः समद्रुतं हरिद्रनीलहरितताम्रै वर्णैरुपद्रुतं क्षीणस्य कासमानस्य यच्च तच्च न सिद्ध्यति यद्विदोषानुगं यद्वा शान्तं शान्तं प्रकुप्यति मार्गान्मार्गं चरेद्यद्वा याप्यं पित्तम् असृक्षतत् एकमार्गं बलवतो नातिवेगं नवोत्थितं रक्तपित्तं सुखे काले साध्यं स्यात् निरुपद्रवं स्निग्ध उष्णमरुक्षं च रक्तपित्तस्य कारणम् अधोगस्य उत्तरं प्रायं पूर्वं स्यात् ऊर्ध्वगस्य तु ऊर्ध्वगं कफसंसृष्टम् अधोगं मारुतानुगं द्विमार्गं कफवाताभ्याम् उभायाम् अनुबध्यते अक्षीणबलमांसस्य रक्तपित्तं यदश्नतः तद्दोष दुष्टमुत्कृष्टं नादौ स्तम्भनमर्हति गलग्रहं पूतिनस्य मूर्छायम् अरुचिं ज्वरं गुल्मं प्लीहाणम् अनाहं किलासं कृच्छ्रमुत्रतां कुष्ठानि अर्षांसि विसर्पं वर्णनाशं भगन्धरं बुद्धीन्द्रियोपरोधं च कुर्यात् संवित्तमादिताः तस्मादुपेक्षं बलिनो बलदोषविचारिणा रक्तपित्तं प्रथमतः प्रवृद्धं सिद्धिमिच्छता प्रायेण हि समुत्कृष्टम् आमदोषात् शरीरिणां वृद्धिं प्रयाति पित्तासुरुक् तस्मात् लङ्घयामादिताः मार्गौ दोषानुबन्धं च निदानं प्रसमीक्ष्य च लङ्घनं रक्तपित्तादौ तर्पणं वा प्रयोजयेत् प्रीभैरचन्दन उशिरमुस्तपर्पटकैः श्रुतं केवलं श्रुतशितं वा दद्यात्तोऽयं पिपासवे ऊर्ध्वगे तर्पणं पूर्वं पेयां पूर्वम् अधोगते कालसात्म्यानुबन्धज्ञो दद्यात् प्रकृतिकल्पवित् जलं खर्जुरमृद्विका मधुकैः सपरुषकैः श्रुतशीतं प्रयोक्तव्यं तर्पणार्थेश शर्करं तर्पणं सघृतक्षोद्रं लाजचूर्णैः प्रदापयेत् ऊर्ध्वकं रक्तपित्तं तत् पीतं काले व्यापोहति मन्दाग्निरम्लसात्म्याय यत्साम्लम् अपि कल्पयेत् दाढिम अम्लकैर्विद्वान् अम्लार्थं च अनुदापयेत् शालिषष्टिकनिवार कोरदूष प्रशान्तिकः शामकाश्च प्रियङ्गुश्च भोजनं रक्तपित्तिनां मुद्गामसुराश्चणकाः स मकुष्ट अडकीफलाः प्रशस्ताः सुपयूषार्थे कल्पिता रक्तपित्तिनां पटोलनिम्बवेत्राग्रप्लक्षवेतसपल्लवाः किराततिक्तं शाकं गण्डीरास कठिल्लकाः कोविदारस्य पुष्पाणि काश्मर्यस्य अथ शाल्मलेः अन्नपानविधौ शाकं यच्चान्यद् रक्तपित्तरुत्शाखार्थं शाकसात्म्यानां तच्छस्तं रक्तपित्तिनां सुन्नं वा सर्पिषाभृष्टं युष्वद्वा विपाचितं पारावतान् कपोतांश्च लाभान् रक्ताक्षवर्तकान् शशाङ्कपिञ्जलान्नेनान् हरिणान् कालपुच्छकान् रक्तपित्ते हितान् विद्यात्
रसांस्तेषां प्रयोजयेत् ईषद् अम्ल अनम्लान् वा घृतभृष्टान् सशर्करान् कफानुगे यूषशाकं दद्यात् वातानुगे रसं रक्तपित्ते यवागूनाम् अतः कल्प प्रवक्ष्यते पद्म उत्पलानां किञ्जलकाः पृश्निपर्णी प्रियङ्गुकाः जले साध्यारसे तस्मिन् पेया स्याद् रक्तपित्तिनां चन्दन उशिरलोध्राणां रसे तद्वत्सनागरे किराततिक्त उशिरमुस्तानां तद्वदेव च धातकी धन्वयास अम्बु बिल्वानां वारसे श्रुता मसूरपृश्निपर्ण्योर्वा स्थिराम् उद्गरसेऽथवा रसे हरेणुकाणां वा सघृते सबलारसे सिद्धापारावतादीनां रसे वास्यु पृथक् पृथक् इत्युक्ता रक्तपित्तज्ञा शीता स मधुशर्कराः यवाग्वा कल्पना चैषा कार्या मांसरसेष्वपि शशवास्तुकौशस्थो विबन्धे रक्तपित्तिनां वातोल्बणे तित्तिरिः स्यात् उदुम्बररसे श्रुतः मयूराः प्लक्षनिर्यूहे न्यग्रोधस्य च कुक्कुटाः रसे बिल्वोत्पलादीनां वर्तक क्रकरौ हितौ तृष्यते तिक्तकैः सिद्धं तृष्णाघ्नं वा फलोदकं सिद्धं विदारिगन्धाद्यैर् अथवा श्रुतशीतलं ज्ञात्वा दोषा व अणुबलौ बलम् आहारमेव च जलं पिपासवे तद्यात् विसर्गात् अल्पशोऽपि वा निदानं रक्तपित्तस्य यत्किञ्चित् सम्प्रकाशितं जीवित आरोग्यकामेस्तत् न सेव्यं रक्तपित्तिभिः इत्यान्नपानं निर्दिष्टं क्रमशो रक्तपित्तनुत् वक्ष्यते बहुदोषाणां कार्यं बलवतां च यत् अक्षीणबलमांसस्य यस्य सन्तर्पणोत्थितं बहुदोषं बलवतो रक्तपित्तं शरीरिणाः काले संशोधनार्हस्य तद्धरे निरुपद्रवं विरेचनेन ऊर्ध्वभागम् अधोभागं वमनेन च त्रिवृताम् अभयां प्राज्ञा फलान्य आरग्वदस्य वा त्रायमाणां गवाक्षा वा मूलम् अमलकानि वा विरेचनं प्रयुञ्जीत प्रभूत मधुशर्करं रसप्रशस्यते तेषां रक्तपित्ते विशेषताः वमनं मदनोन्मिश्रा मन्था स क्षोद्रशर्कराः सशर्करं वा ससलिलम् इक्षूणां रस एव वा वत्सकस्य फलं मुस्तं मदनं मधुकं मधु अधोवहे रक्तपित्ते वमनं परमुच्यते ऊर्ध्वगे शुद्धकोष्ठस्य तर्पणादिक्रमो हितः अधोगते यवा ग्वार्दीर्ण चेतस्यात् मारुतो बलि बलमांसपरीक्षीणं शोकभाराद्वकर्षितं ज्वलनादित्यसन्तप्तं मन्येर्वा क्षीणमामये गर्भिणीं स्थविरं बालं वृक्ष अल्पप्रमिताशिनम् अवम्य विरेचन् वा यं पश्येद् रक्तपित्तिनं शोषेण सानुबन्धं वा तस्य संशमनी क्रिया शस्यते रक्तपित्तस्य परं साथ प्रवक्ष्यते अटरूषक मृत्विका पथ्याक वातास शर्करा मधुमिश्राः श्वासकास रक्तपित्त निबर्हणः अटरूषक निर्यूहे प्रियंगुं मृत्तिकाञ्जने विनीयलोध्रं शूद्रं च रक्तपित्त हरं पिबेत् पद्मकं पद्मकिञ्जलकं दुर्वां वास्तुकमुत्परं नागपुष्पञ्चलोध्रं च तेन एव विधिना पिबेत् प्रपौण्डरिकं मधुकं मधु च अश्वशक्रुद्रसे यवाश्रुभुङ्गरजोस्सोर्मूलं वा गोशक्रुद्रसे विनीय रक्तपित्तघ्नं पेयं स्यात् तण्डुलाम्बुना युक्तं वा मधुसर्पिभ्यां लीयाद् गोश्व शक्रुद्रसं खदिरस्य प्रियङ्गूणां कोविदारस्य शाल्मलेः पुष्पचूर्णानि मधुना लीयात् रक्तपित्तिकाः शृङ्गाटकानां लाजानां मुस्तखर्जुरयोरपि लीयात् चूर्णानि मधुना पद्मानां केशरस्य च धन्वजानाम् अश्रुलीयात् मधुना मृगपक्षिणां सक्षोद्रं ग्रथिते रक्ते लीयात् पारावतं शकृत् उशीरकालीयकलोद्रपद्मक प्रियङ्गुकाट्फलशङ्गकैरिकाः पृथक् पृथक् चन्दनतुल्यभागिकाः सशर्करास्तण्डुलुधावनाप्लुताः रक्तं सपित्तं तमकं पिपासां दाहं च पित्ता शमयन्ति सद्याः किराततिक्तं क्रमुकं समुस्तं प्रपौण्डरिकं कमलोत्पले च रिबेरमूलानि पटोलपत्रं दुरालभापर्पटको मृणालम् धनञ्जयो उदुम्बरवेतसत्वं न्यग्रोधशालेयवसासकल्त्वक् तुगालतावेतसतण्डुलीयं ससारिवं मोचरसासमङ्गा पृथक् पृथक् चन्दनयोजितानि तेनैव कल्पेन हितानि तत्र निशीस्थिता वा स्वरसीकृता वा कल्कीकृता वा मृदिता श्रुता वा एते समस्ता गणशाः पृथक् वा रक्तं सपित्तं शमयन्ति योगाः मुद्गासलाजास यवास कृष्णाः स उषेरमुस्तास चन्दनेन बलाजले पर्युषिता कषाय रक्तं सपित्तं शमयन्त्योदीर्णं वैदूर्यमुक्ता मणिगैरिकाणां मृच्छङ्ग हेमामलकदोकोदकानां मधूदकस्यैक्षूरसस्य चैव पानाच्छमं गच्छति रक्तपित्तम् उशीरपद्मोत्पलचन्दनानां पक्वस्य लोष्टस्य च य प्रसादा सशर्कराक्षोद्रयुत सुशीतो रक्तातियोगप्रशमाय देयाः प्रियङ्गुकाचन्दनलोद्रसारिवा मधुकमुस्ताभयधातकी जलं समृत्प्रसादं सह व्यष्टिकाम्बुना सशर्करं रक्तनिबर्हणं परम्
कषाय योगैर्विविधैर्यथोक्तैर्दीप्ते अनले श्लेष्मणि निर्जिते च यद्रक्तपित्तं प्रशमं न याति तत्रानिला स्यादनु तत्र कार्यं छागं पयस्यात् परमं प्रयोगे गव्यं श्रुतं पञ्चगुणे जले वा सशर्करं माक्षिकसं प्रयुक्तं विदारिगन्धादिगणैः श्रुतं वा द्राक्षाश्रुतं नागरकैः श्रुतं वा बलाश्रुतं गोक्षुरकैः श्रुतं वा सजीवकं सर्षभकं ससर्पि पयप्रयोज्यं सीतया श्रुतं वा शतावरि गोक्षुरकैः श्रुतं वा श्रुतं पयो वापि अथ पर्णिनिभिः रक्तं निहन्त्याशु विशेषतस्तु यन्मूत्रमार्गात् सरुजुं प्रयाति विशेषतो विट्पथ संप्रवृत्ते पयोमतं मोक्षरसेन सिद्धं वटावरोहैर्वटाशृङ्गैर्वा रिबेर्निलोत्पलनागरैर्वा कषाय योगान् पयसा पुरा वा पित्वानुचाद्यात् पयस्यैव शालीन् कषाय योगैरथवा विपक्वम् एतैः पिबेत् सर्पिरतिस्विन्ने च वासां शाखां सपलाशमूलां कृत्वा कषायं कुसुमानि च स्याः प्रदाय कल्कं विपचेद्घृतं तत्सक्षोद्रमाश्वेव निहन्ति रक्तम् इति वासाघृतम् पलाशवृन्तस्वरसेन सिद्धं तस्यैव कल्केन मधुद्रवेण लीयाद्घृतं वत्सककल्कसिद्धं तद्वत्समङ्गोपललोद्रसिद्धं स्यात्रायमाण विधिरेष एव सौदुम्बरे चैव पटोलपत्रे सर्पीषपित्तज्वरनाशनानि सर्वाणि शस्तानि च रक्तपित्ते अभ्यङ्गयोगा परिषेचनानि सेकावकाः शयनानि भीष्म शीतो विधिर्भस्ति विधानमग्रं पित्तज्वरे यत्प्रशमाय दिष्टं तद्रक्तपित्ते निखिलेन कार्यं कालञ्च मात्राञ्च पुरा समीक्ष सर्पिर्गुणाये च हिताक्षतेभ्यस्ते रक्तपित्तं शमयन्ति सद्याः कफानुबन्धे रुधिरे सपित्ते कण्ठागते स्याद्ग्रथिते प्रयोगा युक्तस्य युक्ता मधुसर्पिशौश्राक्षारस्य चैव उत्पलनालजस्य मृणालपद्मोत्पलकेशराणां तथा पलाशस्य तथा प्रियङ्गोः तथा मधुकस्य तथासनस्य क्षारा प्रयोज्या विधिनेव तेन शतावरिदाडिमतिं तिडीकं काकोलिमेदे मधुकं विदारिं पिष्ट्वा च मूलं फलपूरकस्य घृतं पचेत् क्षीरचतुर्गुणन्याः कासज्वराणाः विबन्धशूलं तद्रक्तपित्तं च घृतं निहन्यात् यत्पञ्चमूलैरथ पञ्चभिर्वा सिद्धं घृतं तच्च तदर्थकारी इति शतावर्यादिघृतम् कषाय योगाय इह उपदिष्टास्ते चवपीडे विषजा प्रयोज्याः घ्राणात् प्रवृत्तं रुधिरं सपित्तं यदा भवेत् निःसृतदुष्टदोषं रक्ते प्रदुष्टे अवपीडबन्धे दुष्टप्रतिशाय शिरो विकाराः रक्तं सपूयं कूनपश्चगन्धाः स्याद्घ्राणनाशा कृमयश्च दुष्टाः नीलोत्पलं गैरिकशङ्खयुक्तं सचन्दनं स्यात्तु सीताजलेन नस्यं तथाम्रास्थिरसा समङ्गा सदातकी मोचरसासलोध्राः द्राक्षारसस्यैक्षूरसस्य नस्यं क्षीरस्य दुर्वास्वरसस्य चैव यवासमूलानि पलाण्डुमूलं नस्यं तथा दाडिमपुष्पतोयं प्रियालतैलं मधुकं पयश्च सिद्धं घृतं माहिषमाज आजिकं वा अम्रास्ति पूर्वैः पयसा च नस्यं ससारि वै स्यात् कमलोत्पलैश्च भद्रश्रियं लोहितचन्दनं च प्रपौण्डरीकं कमलोत्पले च उषीरवाणीरजलं मृणालं सहस्रवीर्या मधुकं पयस्य शालिक्षुमूलानि यवागसगुन्द्रा मूलं नलानां कुशकाशयोश्र कुचन्दनं शैवलमप्यनन्ता कालानुसार्या तृणमूलमृद्धिः मूलानि पुष्पाणि च वारिजानां प्रलेपनं पुष्करिणे मृदुश्च औदुम्बराश्वत्थमधुकलोद्रा कषाय वृक्षा शिशिराश्च सर्वे प्रदेहकल्पे परिषेचने च तथावगाहे कृतैलसिद्धौ रक्तस्य पित्तस्य शान्तिमिच्छन् भद्रश्रियादीनि भिषक्प्रयुञ्जात् धारागृहं भूमिगृहं सुशीतं वनं च रम्यं जलवातशीतं वैदूर्यमुक्तामणिभाजनानां स्पर्शाश्रदाहे शिशिराम्बुशीताः पत्राणि पुष्पाणि च वारिजानां क्षोमं च शीतं कदलीदलानि प्रच्छादनार्थं शयनासनानां पद्मोत्पलानां च दला प्रशस्ताः प्रियङ्गुकाचन्दन रूषितानां स्पर्शा प्रियाणां च वराङ्गनानां दाहे प्रशस्ता सजला सुशीता पद्मोत्पलानां च कलापवाताः सारिद्वदानां हिमवद्दरीणां चन्द्रोदयानां कमलाकराणां मनूनुकूला शिशिराश्च सर्वा कथा सरक्तं शमयन्ति पित्तम् तत्र श्लोकौ
हेतुं वृद्धिं संज्ञां स्थानं लिङ्गं पृथक् प्रदुष्टस्य मार्गौ साध्यमसाध्यं याप्यं कार्यक्रमं चैव पानान्नमिष्टमेव च वर्जं संशोधनं च शमनं च गुरुः उक्तवान्यत्वात् चिकित्सिते रक्तपित्तस्य इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सितस्थाने रक्तपित्तचिकित्सितं नाम चतुर्थोऽध्यायः। पञ्चमोऽध्यायः अथातो गुल्मचिकित्सितं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः सर्वप्रजानां पितृवत्सरण्या पुनर्वसुर्भूतं भविष्यदीशाः चिकित्सितं गुल्मनिबर्हणार्थं प्रोवाच सिद्धं वदतां वरिष्ठाः विश्लेष्मपित्तातिपरिस्रवाद्वतैरेव वृद्धैः परिपीडनाद्वा वेगैरुदीर्णैर्विहतेरधो वा बाह्याभिघातेरतिपीडनैर्वा रुक्षान्नपाणैरतिसेवितैर्वा शोकेन मिथ्याप्रतिकर्मणा वा विचेष्टितैर्वा विषमातिमात्रैः कोष्ठे प्रकोपं समुपैति वायुः कफञ्च पित्तञ्च सदुष्टवायुरुद्धूय मार्गान् विनिबद्धयताभ्यां रुत्नाभिपार्श्वोदरबस्तिशूलं करोत्यथो याति न बद्धमार्गा पक्वाशय पित्तकफाशये वा स्थिता स्वतन्त्रा परसंशयो वा स्पर्शोपलभ्य परिपिण्डित्वात् गुल्मो यथा दोषम् उपैति नाम वस्तौ जनाभ्यां हृदि पार्श्वयोर्वा स्थानानि गुल्मस्य भवन्ति पञ्चात्मकस्य प्रभवं तु तस्य वक्ष्यामि लिङ्गानि चिकित्सितञ्च रुक्षान्नपानं विषमातिमात्रं विचेष्टितं वेगविनिग्रहश्च शोकोऽभिघातोऽतिमलक्षयश्च निरन्नता च अनिलगुल्महेतुः यस्थानसंस्थानरुजां विकल्पं विड्वात् सङ्गं गलवक्त्रशोषं शावारुणत्वं शिशिरज्वरञ्च हृत्कुक्षिपार्श्वांस शिरोरुजञ्च करोति जीर्णेऽभ्यधिकं प्रकोपं भुक्ते मृदुत्वं समुपैति यश्च वातात् स गुल्मो न च तत्र रुक्षं कषाय तिक्तं कटुचोपशेते कट्वं लतीक्ष्णोष्णविदाहि रुक्ष क्रोधातिमत्यार्क हुताशसेवा आमाभिघातो रुधिरञ्च दुष्टन् पैत्यस्य गुल्मस्य निमित्तमुक्तं ज्वरा पिपासा वदनाङ्गरागा शूलं महज्जीर्यति भोजने च स्वेदो विदाहो व्रणवच्च गुल्मा स्पर्शा सहापैत्तिकगुल्मरूपं शीतं गुरुस्निग्धमचेष्टनं च सम्पूर्णं प्रस्वप्नं दिवा च गुल्मस्य हेतुकफसम्भवस्य सर्वस्तु दिष्टो निचयात्मकस्य स्थैमित्यशीतज्वरगात्रसादरुल्लासकासरुचिगौरवाणि शैत्यं रुगल्पा कठिनोन्नत्वं गुल्मस्य रूपाणि कफात्मकस्य निमित्तलिङ्गान् उपलभ्य गुल्मे द्विदोषजे दोषबलाबलञ्च व्यामिश्रलिङ्गान् परांस्तु गुल्मांस्त्रीणादिदेशोदौषधकल्पनार्थं महारुषं दाहपरीतमश्ममोत्तत् उन्नतं शीघ्रविदाहि दारुणम् मनःशरीरग्निबलापहारिणं त्रिदोषजं गुल्ममसाध्यमादिशेत् ऋत्वावनहारातया भयेन विरुक्षणैर्वेगविनिग्रहीश्र संस्तम्भनोल्लेखनयो निर्दोषैर्गुल्मा स्त्रियां रक्तभवोऽभ्युपैति यस्पन्दते पिण्डित एव नाङ्गैश्चिरात् सशूलासं गर्भलिङ्गाः सरोधीरा स्त्रीभव एव गुल्मो मासे व्यतीते दशमे चिकित्स्याः क्रियाक्रम अथा सिद्धं गुल्मीनां गुल्मनाशनं प्रवक्ष्यामत ऊर्ध्वं च योगान् गुल्मनिबर्हणान् वृक्षव्यायामचं गुल्मं वातिकं तीव्रवेदनां बद्धविन्मारुतं स्नेहिराधितसमुपाचरेत् भोजनाभ्यञ्जनैः पानेर्निरूहैः स अनुवासनैः स्निग्धस्य विषुजा स्वेदा कर्तव्यो गुल्मशान्तये स्रोतसां मार्दवं कृत्वा जित्वा मारुतमुल्बणं भित्वा पिबन्धं स्निग्धस्य स्वेदो गुल्ममपोहति स्नेहपानं हितं गुल्मे विशेषेण ऊर्ध्वनाभिजे पक्वाशयगते बस्तिरुभयं जठराश्रये दीप्त्यग्नौ वातिके गुल्मे विबन्धे अनिलवर्चसोः बृहणानि अन्नपानानि स्निग्धोष्णानि प्रयोजयेत् पुनः पुनः स्नेहपानं निरूहा सनुवासनाः प्रयोज्या वातगुल्मेषु कफपित्तानुरक्षिणा कफो वाते जितत्प्राये पित्तं शोणितमेव वा यदि कुप्यतिवातस्य क्रियमाणे चिकित्सिते यथोर्वणस्य दोषस्य तत्र कार्यं विसर्जितम् आदावन्ते च मध्ये च मारुतं परिरक्षता वातगुल्मे कफो वृद्धो हत्वाग्निमरुचं यदि उल्लासं गौरवं तन्द्रा जनयेत् उल्लेख्येत् ततं शूलान् अनाविबन्धेषु गुल्मे वात कफोल्बणे वर्तया गुटिकाश्चूर्णं कफवातहरं हितं पित्तं वा यदि संवृद्धं सन्तापं वातगुल्मिनाः कुर्याद्विरेच्छा स भवेत् सस्नेहिरनुलोमिकैः गुल्मो यत् अनिरादीनां कृते सम्यग्भिषज्जिते न प्रशाम्यन्ति रक्तस्य सो अवसेकात् प्रशाम्यति स्निग्ध उष्णेन उदिते गुल्मे पैत्तिके संसनं हितं वृक्ष उष्णेन तु सम्भूते सर्पे प्रशमनं परं पित्तं वा पित्तगुल्मं वा ज्ञात्वा पक्वाशय स्थितं काल
बालविनिर्हरेत् सद्याः स तिक्ते क्षीरवस्तिभिः पयसा वा सुखोष्णेन स तिक्तेन विरेचयेत् भिषक् अग्निबलापेक्षी सर्पिषा तैलवकेन च वा तृष्णाज्वरपरिदाह शूलस्वेदाग्निमार्दवे गुल्मिनाम् अर्चौचापि रक्तम् एव अवसेचयेत् छिन्नमूला विदह्यन्तेन गुल्मा यान्ति च क्षयं रक्तं हि वम्लतां याति तच्च नास्ति रुद्धोषं परिम्लानं जाङ्गलैस्तर्पितं रसैः समाश्वस्तं सशेषार्तिं सर्पिरभ्यासयेत् पुनः रक्तपित्तातिवृद्धत्वात् क्रियाम् अनुपलभ्य च यदि गुल्मो विदह्येत् शस्त्रं तत्र विषज्जितं गुरुकठिनसंस्थानो गूढमांसान्तराश्रयः अविवरणास्थिरश्चैव हि अपक्वो गुल्म उच्यते दाहशूलार्थिसंक्षोभस्वप्ननाशारतिर्ज्वरैः विदह्यमानं जानीयात् गुल्मं तम् उपनाहयेत् विदाहलक्षणे गुल्मे बहिस्तुङ्गे समुन्नते शावे सरक्तपर्यन्ते संस्पर्शे बस्ति सन्निभे निपीडेत्तोन्नते स्तब्धे सुप्ते तत्पार्श्वपीडनात् तत्रैव पिण्डिते शूले सम्पक्वं गुल्ममादिशेत् तत्र धान्वन्तर्याणाम् अधिकारक्रियाविधौ वैद्यानां कृतयोग्यानां व्यधशोधनरोपणे अन्तर्भागस्य च पियेतत् पच्यमानस्य लक्षणं हृत्कोडशूनतान्तस्ते बहिस्ते पार्श्वनिर्गतिः पक्वास्रोतांसि संक्लेद्य व्रजत्य ऊर्ध्वम् अधोऽपि वा स्वयं प्रवृत्तं तं दोषम् उपेक्षेत् हिताशनैः दशाहं द्वादशाहं वा रक्षन् विषकुपत्रवान् अत ऊर्ध्वं हितं पानं सर्पिषा स विशोधनं शुद्धस्य तिक्तं सक्षोद्रं प्रयोगे सर्पिरिष्यते शीतलैर्गुरुभिः स्निग्धैर्गुल्मे जाते कपात्मके अवम्यस्याल्पकायाग्नेः कुर्यात् लङ्घनमादिताः मन्दोऽग्निर्वेदना मन्दा गुरुस्तिमितकोष्ठता स उत्क्लेशा च आरुचिर्यस्य स गुल्मे भवनोपगाः उष्णिरेव उपचर्यश्च कृतेव मनलङ्घने योज्यश्च आहार संसर्गो भेषजैः कटुतिक्तकैः सानाहं सविबन्धं च गुल्मं कठिनम् उन्नतम् दृष्ट्वा आदौ स्वेदयत्य युक्त्या स्विन्नं च विलयेद्भिषक् लङ्घन उल्लेखने स्वेदे कृते अग्नौ सम्प्रदुक्षिते कफगुल्मी पिबेत् काले सक्षार कटुकं घृतं स्थानादपसृतं ज्ञात्वा कफगुल्मं विरेचनैः सस्नेहिर्बस्तिभिर्वापि शोधयेद्दाशमूलिकैः मन्दे अग्नौवनिले मूढे ज्ञात्वा सस्नेहमाशयं गुटिकाचूर्णनिर्यूहाः प्रयोज्या कफगुल्मिनां कृतमूलं महावास्तुं कठिनं स्तिमितं गुरुं जयेत्कफकृतं गुल्मं क्षारारिष्टाग्निकर्मभिः दोषप्रकृतिगुल्म ऋतुयोगं वृद्ध्वा कपोल्बने बलदोषप्रमाणज्ञाः क्षारं गुल्मे प्रयोजयेत् एकान्तरं द्वयन्तरं वा त्रयं विश्रम्य वा पुनः शरीरबलदोषाणां वृद्धिक्षपणकोविदाः श्लेष्माणं मधुरं स्निग्धं मांसक्षीरकृताशिनः छित्त्वा शयाक्षारा शरत्वाच्चारयत्यधः मन्दे अग्नौ रुचो सात्मे मध्ये सस्नेहमश्नतां प्रयोज्या मार्गशुद्ध्यर्थम् अरिष्टा कफगुल्मिनाम् लङ्घन उल्लेखनैः स्वेदैः सर्पिर्पाणैर्विरेचनैः बस्तिभिर्गुटिकाचूर्णक्षार अरिष्टगुणैरपि श्लेष्मिकाः कृतमूलत्वाद्यस्य गुल्मो न शाम्यति तस्य दाहोरिते रक्ते शरलोहादिभिर्हितैः औष्ण्यात्तैक्ष्ण्याच्च शमयेत् अग्निगुल्मे कफानिलौ तयोः शमाच्च सङ्घातो गुल्मस्य विनिर्वर्तते दाहे धान्वन्तर्याणाम् अत्रापि विषजाम्बलं क्षारप्रयोगे विषजां क्षारतन्त्रविदाम्बलं व्यामिश्रिद्रोषे व्यामिश्र एष एव क्रियाक्रमः सिद्धानतः प्रवक्ष्यामि योगान् गुल्मनिबर्हणाम् सिद्धान् अतः प्रवक्ष्यामि योगान् गुल्मनिबर्हणान् तृष्णत्रिफलाधान्य विडङ्ग चव्यचित्रकैः कल्कीकृतैर्घृतं सिद्धं सक्षीरं वातगुल्मनुत् इति तृष्णाधिघृतम् एत एव च कल्काः स्यूकषाया पञ्चमूलिकाः द्विपञ्चमूलिको वापि तद्घृतं गुल्मनुत्परम् इति तृष्णाधिघृतं परम् षट्फलं वापि वेत्सर्पिर्युक्तं राजयक्ष्मणि प्रसन्नया वा क्षीरार्थं सुरया दाडिमेन वा दध्ना सरेण वा कार्यं घृतं मारुतगुल्मनुत् हिङ्गुसोवर्चलाजाजी पिडदाडीमदीप्यकाैः पुष्करव्योषधन्याक वेतसक्षारचित्रकैः षटिवजाजगन्धैः एलासूरसैश्च विपाचितं शूल अनाहरं सर्पिर्दध्ना च अनिलगुल्मिनाम् इति हिङ्गुसौवर्चलाद्यघृतम् हपुषा व्योषपृथ्वी काचव्यचित्रकसैन्धवैः साजाजी पिप्पलीमूलदीप्यकैर्विपचेद्घृतं सकोलमूलकरसं सक्षीरदधिदाडिमं तत्परं वातगुल्मग्नं शूल अनाह विमोक्षणं योन्य अर्शोग्रहणी दोष श्वासका सरुचिज्वरान् बस्तिरुत्पार्श्वशूलं च घृतं मेहद्व्यपोहति इति हपुषाद्यं घृतं पिप्पल्या पीचुरध्योर्ध्वात् दाडिमाद्विपलं फलं धान्यात् पञ्चघृतात् शुण्ठ्याः कर्षक्षीरं चतुर्गुणं सिद्धम् एतैर्घृतं सद्यो वातगुल्मं व्यपोहति योनिशूलं शिरशूलम् अर्शांसि विषं ज्वरम् इति पिप्पल्याद्यं घृतम् घृतानाम् औषधगणाय एते परिकीर्तिता ये चूर्णयोगा वर्त्यस्ता कषायस्ति च गुल्मिनां कोलदाडिम घर्माम्बूसुरा मण्डा अम्लकाञ्जिकैः शूल अनाहरिपेया बीजपूररसेन वा चूर्णानि मातुलुङ्गस्य भावितानि रसेन वा कुर्याद्वर्ती स गुटिका गुल्म अनाह अर्तिशान्तये हिङ्गुत्रिकुटं
हिंगू त्रिकटुकं पाठां हपूषाम् अभयां शटीम् अजमोदाजगन्धे च तिन्तिलिकम् अम्लवेतसो दाडिमं पुष्करं धान्यम् अजाजिं चित्रकं वचां द्वौ क्षारो लवणे द्वे च चौव्यं चैकत्र चूर्णये चूर्णम् एतत् प्रयोक्तव्यम् अन्नपानेषु अन्त्यतम् प्राग्भक्तम् अथवा पेयं मध्येन उष्णोदकेन वा पार्श्वरुद्बस्ति शूलेषु गुल्मे वात कफात्मके अनाहे मूत्रकृच्छे च शूले च गुदयोनिजे गृहण्यर्षो विकारेषु प्लीहि पाण्ड्वामये रुचौ उरो विबन्धे हिक्कायां कासे श्वासे गलग्रहे भावितं मातुलुङ्गस्य चूर्णमेतद्रसेन वा बहुशो गुटिकाकार्या कार्मुकास्योस्त्वधिकम् इति हिङ्गवादिचूर्णं गुटिका च मातुलुङ्गरसो हिङ्गु दाडिमं बिडसेन्दवे सुरामण्डेन पातव्यं वातगुल्मरुजापहम् शटी पुष्कर हिंगु अम्लवेत सक्षार चित्रकान् धान्यकं च यवानीं च विडङ्गं सैन्दवं वचां स चौव्य पिप्पली मूलाम् अजगन्धां स दाडिमाम् अजाजिं च अजमोदां च चूर्णं कृत्वा प्रयोजयेत् रसेन मातुलुङ्गस्य मधुशुक्तेन वा पुनः भावितं गुटिकां कृत्वा सुपिष्ट्वां कोलसंमितां गुल्मं प्लीहाणाम् अनाहं श्वासं कासं रोचकं हिक्कां हृद्रोगम् अर्षांसि विविधां शिरसोरुजं पाण्ड्वामयं कफोत्क्लेशं सर्वजां च प्रवाहिकां पार्श्वरुद्बस्ति शूलं च गुटिकायश व्यपोहति नागरार्धफलं पिष्ट्वा द्वे फले लुञ्चितस्य च तिलस्यैकं गुडफलं क्षीरेण उष्णेन च नापिबेत् वातगुल्मम् उदावर्तन् योनिशूलं च नाशयेत् पिबेत् एरण्यजं तैलं वारुणिमण्डमिश्रितं तदेव तैलं पयसा वातगुल्मी पिबेत् नरः श्लेष्मणि अनुबले पूर्वं हितं पित्तानुगे परं साधये शुद्धशुष्कस्य लशुनस्य चतुष्फलं क्षीरोदके अष्टगुणिते क्षीरशेषं च नापिबेत् वातगुल्मम् उदावर्तं गृध्रसिं विषमज्वरं हृद्रोगं विदर्दिं शोथं साधयत्याशु तत्पयाः इति लशुनक्षीरम् तैलं प्रसन्ना गोमूत्रम् अरनालं यवाकृजं गुल्मं जठरम् अनाहं पीतम् एकत्र साधयेत् इति तैलपञ्चकं पञ्चमूलिकषायेन सक्षारेण शिलाजतु पिबेत् तस्य प्रयोगेन वातगुल्मात् प्रमुच्यते इति शिलाजतु प्रयोगः वाट्यं पिप्पलियूषेण मूलकानां रसेन वा भुक्त्वा स्निग्धम् उदावर्ताद् विमुच्यते शूल अनाह विबन्धार्थं स्वेदयेत् वातगुल्मिनं स्वेद विधावुक्तैर्नाडी प्रस्तरशङ्करैः बस्तिकर्म परं विद्यात् गुल्मग्नं तद्धिमारुतं स्वे स्थाने प्रथमं जित्वा सद्यो गुल्ममपोहति तस्माद्भीक्ष्णशो गुल्मा निरूहैः सनुवासनैः प्रयुज्यमानैः शाम्यन्ति वातपित्तकफात्मकाः गुल्मग्ना विविधा दृष्टा सिद्धा सिद्धीषु वस्तयाः गुल्मग्नानि च तैलानि वक्ष्यन्ते वातरोगिके तानि मारुतजे गुल्मे पानाभ्यङ्ग अनुवासनैः प्रयुक्तान्याशु सिद्ध्यन्ति तैलं हि अनिलचित्परं नीलिनी चूर्णसंयुक्तं पूर्वोक्तं घृतमेव च समलाय प्रदातव्यं शोधनं वातगुल्मिने निलिनीतिर्वृदन्ति पथ्या कम्पिल्लकैः स शोधनार्थं घृतं देयं स बिडक्षारनागरं निलिनीं त्रिफलां रास्नां बलां कटुकरोहिणीं पचेद्विडङ्गं व्याधिं च पलिकानि च लाडके तेन पादावशेषेण घृतप्रस्थं विपाचयेत् तद्नाप्रस्थेन संयोज्य सुधाक्षीरफलेन च ततो घृतफलं दद्यात् यवागुमण्डमिश्रितं जीर्णे सम्यक् विरिक्तिं च भोजयेत् रसभोजनं गुल्मकुष्ठ उदरव्यंग शोक पाण्ड्वामयज्वरान् श्वित्रं प्लीहाणम् उन्मादं घृतम् एतद्व्यपोहति इति निलिन्याब्धघृतं कुक्कुटाश्रमयूराश्रतित्तिरैश्च क्रौञ्चवर्तकाः शालयो मदिरासरपिर्वातगुल्मभिषज्जितं हितम् उष्णं द्रवं स्निग्धं भोजनं वातगुल्मिनां समण्डवारुणिपानं पक्वं वा धान्यकेर्जलं मन्दे अग्नौ वर्धते गुल्मो दीप्ते चाग्नौ प्रशाम्यति तस्मात् नातिसौहित्यं कुर्यात् नाति विलिङ्गनं सर्वत्र गुल्मे प्रथमं स्नेहस्वेदोपपादिते या क्रिया क्रियते सिद्धिं सा याति न विरुक्षिते भिषकत्यैकं बुद्ध्वा पित्तगुल्मम् उपाचरेत् वैरेचणकसिद्धेन सर्पिषा तिक्तकेन वा रोहिणीकटुकानिम्ब मधुक त्रिफलात्वचः करशांस्त्रायमाणा च पटोल त्रिवृतः फले द्वे फले च मसूराणां साध्यम् अष्टो गुण्यम्बसि श्रुतात् शेषं घृतसमं सर्पिषश्च चतुष्फलं पिबेत् सम्मूर्छितं तेन गुल्म शाम्यन्ति पैत्तिकाः ज्वरस्तृष्णा च शूलं च भ्रमो मूर्छा अरुचिस्तथा इति रोहिण्याब्धघृतम् जले दशगुणे साध्यं त्रायमाणाच्चतुष्फलं पञ्चभागा स्थितं पूतं कल्कैः संयोज्य कार्षिकैः रोहिणीकटुकामुस्ता त्रायमाणा दुरालभा कल्केस्तामलकी वीरा जीवन्ति चन्दन उत्पलैः रसस्य अमलकानां च क्षीरस्य च घृतस्य च फलानि पृथक् अष्टाष्टौ दत्त्वा सम्यक् विपाचयेत् पित्तरक्तभवं गुल्मं विसर्पं पैत्तिकं ज्वरं हृद्रोगं कामलां कुष्ठं हन्यात् एतद्घृतोत्तमम् इति त्रायमाणाद्यं घृतं रसेन अमलक इक्षूणां घृतपादं विपाचयेत् पथ्यापादं पिबेत् सर्पिस्तत्सिद्धं पित्तगुल्मनुत् इति अमलकाद्यघृतं द्राक्षां मधुकं खर्जुरं विदारिं सशतावरीं परूषकानि त्रिफलां साधयेत् परसंमितं जलाढके पादशेषे रसम् अमलकस्य च घृतम् इक्षुरसं क्षीरम् अभया कल्कपादिकं साधयेत् घृतं सिद्धं शर्करा क्षोद्रपादिकं प्रयोगात् पित्तगुल्मग्नं सर्वपित्तविकारणुत् इति द्राक्षाद्यं घृतं वृषं
समूलम् आपोत्य पचेत् अष्टगुणे जले शेषे अष्टभागे तस्यैव पुष्पकल्कं प्रदापयेत् तेन सिद्धं घृतं शीतं सक्षोद्रं पित्तगुल्मनुत् रक्तपित्तज्वरश्वासकासरुद्रोगनाशनम् इति वासाघृतम् द्विपदं त्रायमाणाय जलद्विप्रस्थसाधितम् अष्टभागस्थितं पूतं कोष्णं क्षीरसमं पिबेदुपरि तस्सूष्णं क्षीरमेव यथा बलं तेन निर्ऋतदोषस्य गुल्मशाम्यत्तिपैत्तिकाः द्राक्षाभयरसागुल्मे पैत्तिके स गुडं पिबेत् लियात् कम्पिलकं वापि विरेकार्थं मधुद्रवं दाहप्रशमनोऽभ्यङ्गाः सर्पिषा पित्तगुल्मिनां चन्दनाद्येन तैलेन मधुकस्य वा ये च पित्तज्वरहरा स तिक्ता क्षीरवस्तया हितास्ते पित्तगुल्मिभ्यो वक्ष्यन्ते ये च सिद्धिषु शालयो जाङ्गलं मांसं गव्याजे पयसी घृतं खर्जूर अमलकं द्राक्षां दाडिमं सपरूषकम् आहारार्थं प्रयोक्तव्यं पानार्थं सलिलं श्रुतं बलाभिदानि गन्धाद्यै पित्तगुल्म चिकित्सितम् आमाणवै पित्तगुल्मे सामे वा कफवातिके यवागुभिक्षैर्युषैः सन्दुक्षो अग्निर्लङ्घिते शमप्रकोपौ दोषाणां सर्वेषाम् अग्निसंश्रितौ तस्मादग्निं सदा रक्षेत् निदानानि च वर्जयेत् वमनं वमनार्हाय प्रदद्यात् कफगुल्मिने स्निग्धस्विन्नशरीराय गुल्मे शैथिल्यमागते परिवेष्ट्य प्रदीप्तांस्तु बलवजान् अथवा कृशान् विषक्कुम्भे समावाप्य गुल्मं घटमुखे न्यसेत् संगृहीतो यदा गुल्मस्तदा घटमथोद्धरेत् वस्त्रान्तरं ततः कृत्वा भिन्द्यात् गुल्मं प्रमाणवित् विमार्गाज पदाशेर्यथा लाभं प्रपीडयेत् मुद्ग्याद्गुल्मम् एवेकं न तु अन्त्रहृदयं स्पृशेत् तिल एरण्डातसी बीजसर्षपै परिलिप्य च श्लेष्मगुल्मम् अमयपात्रैः सुखोष्णैः स्वेदयेद्भिषक् सव्योषक्षारलवणं दशमूलीश्रुतं घृतं कफगुल्मं जयत्याशु सहिङ्गो बिडदाडिमम् इति दशमूलीघृतं भल्लातकानां द्विपलं पञ्चमूलं फलोन्मितं साध्यं विदानि गन्धाद्यम् आपोत्य सलिलाडके पादशेषे रसे तस्मिन् पिप्पल्लिं नागरं वचात् विडङ्गं ससेन्दवं हिङ्गुं यावशु कम्बिडं शटिं चित्रकं मधुकं रास्नां पिष्ट्वा कर्षसमं भिषक् प्रस्थञ्च पयसो दत्त्वा घृतप्रस्थं विपाचयेत् एतद्भल्लातकघृतं कफगुल्महरं परं प्लीहा पाण्डवामयश्वासग्रहणीरोगकासनुत् इति भल्लातकाद्यं घृतं पिप्पलिमूलचव्यचित्रकनागरैः पलिकैस्सयवक्षारैर्घृतप्रस्थं विपाचयेत् क्षीरप्रस्थं च तत्सर्पिर्हन्ति गुल्मं कफात्मकं ग्रहणि पाण्डुरोगग्नं प्लीहकासज्वरापहम् इति क्षीरषटफलकं घृतं त्रिवृतां त्रिफलां दन्तिं दशमूलं फलोन्वितं जले चतुर्गुणे पक्त्वा चतुर्भागस्थितं रसं सर्पिरेरण्यजं तैलं क्षीरं च एकत्र साधयेत् स सिद्धो मिश्रकस्नेहाः सक्षोद्रा कफगुल्मनुत् कफवातविबन्धेषु कुष्ठप्लीहोदरेषु च प्रयोज्यो मिश्रकस्नेहो योनिशूलेषु च अधिकम् इति मिश्रकस्नेहाः यदुक्तं वातगुल्मग्नं स्रंसनं नीलिनीघृतं द्विगुणं तद्विरेकार्थं प्रयोज्यं कफगुल्मिना सुधाक्षीरद्रवे चूर्णं त्रिवृत्ताया सुभावितं कार्षिकं मधुसर्पिभ्यां लीढ्वा साधु विरेचिते जलद्रोणे विपक्तव्या विंशति पञ्चचाभयाः दन्त्याफलानि तावन्ति चित्रकस्य तथैव च अष्टभागावशेषन्तु रसं पूतम् अधिक्षिपेत् दन्तिस्मं गुडं पूतं क्षिपेत् तत्राभयाश्रिताः तैलार्धकुडवं चैव त्रिवृतायश्च चतुष्फलं चूर्णितं फलम् एकं तु पिप्पली विश्वभेषजं तत्साध्यं लेहवच्छीते तस्मिन् तैलसमं मधु क्षिपेत् चूर्णफलं च एकं त्वगेलापत्रकेशरात् ततो लेहफलं लीढ्वा जग्ध्वा च एकं हरितकिं सुखं विरिच्यते स्निग्धो दोषप्रस्थमनामयं गुल्मं श्वयतुम् अर्शांसि पाण्डुरोगम् अरोचकं रुद्रोगं ग्रहणीदोषं कामलां विषमज्वरं कुष्ठं प्लीहाणम् अनाहम् एषा हन्योपसेविता निरत्ययाः क्रमश्वास्यात् द्रवो मांसरसोदनाः इति दन्तिहरितकी सिद्धा सिद्धिषु वक्ष्यन्ते निरुहा कफगुल्मिनाम् अरिष्टयोगा सिद्धाश्च ग्रहणी अर्ष चिकित्सिते यच्चूर्णं गुटिकायाश्च विहिता वातगुल्मिनां द्विगुणक्षारहिङ्गु अम्ल वेतसास्तथा कफेहिता य एव ग्रहणीदोह्य क्षारास्ते कफगुल्मिनां सिद्ध्यानिरत्यः शस्ता दाहस्त्वन्ते प्रशस्यते प्रपुराणानि धान्यानि जाङ्गला मृगपक्षिणा कौलत्थोमुद्गयूषश्च पिप्पल्या नागरस्य च शुष्कमूलकयूषश्च बिल्वस्य वरुणस्य च चीरबिल्वाङ्कुराणां च यवान्याश्चित्रकस्य च बीजपूरकहिङ्गु अम्लवेतसक्षारदाडिमैः तक्रेण तैलसर्पिभ्यां व्यञ्जना उपकल्पयेत् पञ्चमूलीश्रुतं तोयं पुराणं वारुणि समं कफगुल्मी पिबेत् काले जीर्णं माध्विकमेव वा यवानि चूर्णितं तक्रं बीडेन लवणीकृतं पिबेत् सन्दीपनं वात कफमूत्रानुलोमनं सञ्चिताक्रमशो गुल्मो महावास्तु परिग्रहाः कृतमूलाः सिरानद्धो यद्धा कुर्म इवोन्नताः दौर्बल्यरुचिरुल्लासकासवम्य रतिज्वरैः तृष्णातन्द्रा प्रतिशायैर्युज्यते न स सिद्ध्यति गृहीत्वा सज्वरश्वासं वम्य अतिसारपीडितं रुत्नाभि हस्तपादेषु शोभाकर्षति गुल्मिनं रौधिरस्य तु गुल्मस्य गर्भकालव्यतिक्रमे स्निग्धस्वन्नशरीरायै
दद्यात् स्नेहविरेचनं पलाशक्षारपात्रे द्वे द्वे पात्रे तैलसर्पिषोः गुल्मशैथिल्यजननीं पक्त्वा मात्रां प्रयोजयेत् प्रविद्येत् न यद्देवं दद्यात् योनिविशोधनं क्षारेण युक्तं पललं सुधा क्षीरेण वा पुनः आभ्यां वा भावितान् दद्यात् योनौ कटुकमत्स्यकान् वराहमत्स्यपित्ताभ्यां लक्तकान् वा सुभावितान् अधोहरश्च ऊर्ध्वहरेर्भावितान् वासवाक्षिकैः किन्वन् वासगुडक्षारं दद्यात् योनिविशोधनं रक्तपित्तहरं क्षारं लेहयेत् मधुसर्पिषा लशुनं मदिरां तीक्ष्णं मत्स्यांशास्य प्रदापयेत् बस्तिं सक्षीरगोमूत्रं सक्षारं दाशमूलिकम् अदृश्यमाने रुधिरे दद्यात् गुल्मप्रभेदनं प्रवर्तमाने रुधिरे दद्यात् मांसरसोदनं घृततैलेन चाभ्यङ्गं पानार्थं तरुणीं सुरां रुधिरेति प्रवृत्ते तु रक्तपित्तहरिक्रिया कार्यावातरुगार्तायाः सर्वावात हरि पुनः घृततैलावशेखांश तित्तिरांश चरणायुधान् सुरां समण्डां पूर्वञ्च पाणम् अम्लस्य सर्पिषाः प्रयोजयेदुत्तरं वा जीवनीयेन सर्पिषा अतिप्रवृत्ते रुधिरे सतिक्तेन अनुवासनं तत्र श्लोकाः स्नेहास्वेदा सर्पिर्बस्तिश्चूर्णानि बृंहणं गुडिकाः वमनभिरेकौ मोक्षाः शतजस्य च वातगुल्मवतां सर्पि सतिक्तसिद्धं क्षीरप्रस्रंसनं निरुहाश्च रक्तस्य च अवसेचनम् आश्वासनसंशमनयोगाः उपनाहनं सशस्त्रं पक्वस्याभ्यन्तर प्रभिन्नस्य संशोधन संशमने पित्तप्रभवस्य गुल्मस्य स्नेहास्वेदो भेदोल्लङ्घनम् उल्लेखनं विरेकश्च सर्पिर्बस्तिकुटिकाश्चूर्णम् अरिष्टाश्रसक्षाराः गुल्मस्याहन्ते दाहाः कफजस्याग्रे अपनीतरक्तस्य गुल्मस्य रौधिरस्य क्रियाकमा स्त्रीभवस्य उक्ताः पथ्यान्नपानसेवा हेतूनां वर्जनं यथा सञ्च नित्यं चग्निसमाधिस्निग्धस्य च सर्वकर्माणि हेतुलिङ्गसिद्धिक्रियाक्रमा साध्यता न योगाश्च गुल्मचिकित्सङ्ग्रह एतावान् व्याहृतो अग्निवेशस्य इति अग्निवेशकृते तंत्रे चरकप्रतिसंस्कृते चिकित्सितस्थाने गुल्मचिकित्सितं नाम पंचमोऽध्यायः। आज हम यहाँ पर रुकेंगे वक्त के चलते।